दशकं 59 त्वद्वपुर्णवकलाय कोमलं प्रेमदोहनमशेषमोहनं ब्रह्मतत्त्वपरचिन्मुदात्मकं वीक्ष्य सम्मुहुरर्वहं स्त्रियः मन्मथोन्मथितमानसाक्रमात् त्वद्विलोकनरतास्ततस्ततः गोपिकास्तवनसेहिरे हरे काननोपगतिमप्यहर्मुखे निर्गते भवति तत्तदृष्टयः त्वद्गतेन मनसा मृगेक्षणाः वेणुनादमुपकर्ण्य दूरतः त्वद्विलासकतयाभिरेमिरे काननान्तमिति वान्भवानपि स्निग्धपादपतले मनोरमे व्यत्ययाकलितपादमास्थितः प्रत्यपूरयत वेणुनालिकां मारभाणदुतकेचरीकुलं निर्विकारपशुपक्षिमण्डलं द्रावणं च दृशदामपि प्रभो तावकं व्यजनि वेणुकूजितं वेणुरन्ध्रतरलाङ्गुलीदलं ताळसञ्चलितपादपल्लवं तस्थितं तव परोक्षमप्यहो संविचिन्त्य मुहुर्व्रजाङ्गनाः निर्विशङ्कभवदङ्गदर्शिनीः केचरीकगमृगान् पशूनपि त्वत्पदप्रणयिकाननं च ताः धन्यधन्यमिति नल्वमानयन् आपिबेयमधरामृतं कदाः वेणुभुक्तरसशेषमेकधा दूरतो बत कृतं दुराशयेति आकुलामुहुरिमा समामुहन् प्रत्यहञ्च पुनरित्यमङ्गनाः चित्तयो निजनितात् अनुग्रहात् बद्धरागविवशास्त्वयि प्रभो नित्यमापुरिह कृत्य मूढताम् रागस्तावज्जायते हि स्वभावान् मोक्षोपायो यत्नतस्या स्यात् तासां त्वेकं तद्वयं लब्धमासीत् भाग्यं भाग्यं पाहि मां मारुतेश। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।